Hare Krishna. So I'm sharing Narasimha Kavacham prayers. We'll quickly chant Narasimha Kavacham prayers. This has been written by Prahlad Maharaj. Narasimha Kavacham by Prahlad Maharaj. Narasimha Kavacham Vakshe Prahladenoदितं Pura Sarvarakshakaram Punyam Sarvopadravanashanam Sarvasampatkaram Chaiva Swargamokshapraদাयकam Vyatva Narsimham Devesham Hemasimhasanasthitam विवृतास्यं त्रिनयनं शरदिन्दु समप्रभं लक्ष्म्या लिङ्गितवामाङ्गं विभूतिभिरूपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं शरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतानिर्मलवाससम् इन्द्रादिसुरमौलिष्टसुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतुभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं सौहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नरसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः सर्वगोपी स्तम्भवास फलं मे रक्षतु ध्वनिं नरसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतं मे पातु नरहारि मुनिवार्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपा पातु नरसिंहो रसनं मम वक्त्रं पातीन्दुवदनं सदा प्रह्लादवन्दितः नरसिंहः पातु मे कण्ठं स्कन्दौ भूभृदनन्तकृत् दिव्यास्त्रशोभिता भुज नरसिंहः पातु मे भुजौ करो मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगि साध्यश्च निवासं पातु मे हरिः मद्यं पातु हिरण्याक्षवक्षुकुक्षी विदारणः नाभिं मे पातु नरहारी सुनाभि ब्रह्म संस्तुतः ब्रह्माण्डकोटया कट्यं यस्यासौ पातु मे कठिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरुमनोभवा पातु जानुनी नररूपदृक् जङ्घे पातु धराभारहर्तायोऽसौ नृकेश्वरी सुरराजप्रदा पातु पादौ मे नरहरीश्वरः सहस्रशीर्ष पुरुषः पातु मे सर्वसस्तनं मनोग्रहपूर्वतः पातु महावीराग्रजौनतः महाविष्णु दक्षिणे तु महाज्वालस्तु नैऋतः पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नरसिंहः पातु वायाव्यां सौम्यां भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायक संसारभयता पातु मृत्युर्मृत्युर्मृकेश्वरी इदं नरसिंह कवचं प्रह्लाद मुखमण्डितं भक्तिमान्या पठेनैत्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति असंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानं ग्रहणं विनिवारणं वृश्चिकोरकसम्भूत विषापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोच्चारणकारणं भुजे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयु कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा य पठे नियतो नरः सर्वमङ्गलमाङ्गल्यं मुक्तिं मुक्तिं च विन्दति द्वात्रिंशति सहस्राणि पदे शुद्धात्मनां नृणां कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिर्मन्त्रणां तिलकं बिभ्रियद्यस्तु तस्य ग्राह भयं हरेत् त्रिवारं जपमानस्तु दत्तं वर्याभिमन्त्रे च रसयेद्यो नरो मन्त्रं नरसिंहाध्यानमाचरेत् तस्य रोगप्रणश्यन्ति च कुक्षिसम्भवाः किमत्र भुवनोक्तेन नरसिंहः सदृशो भवेत् मनसा चिन्तितं यातु सत्तच्चाप्नोति असंशयम्। गर्जन्तं गर्जयन्तं निजभुजपतलं शोतयन्तं हदन्तं रूपयन्तं तापयन्तं दिवि भुवि क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संवरन्तं वरन्तं वीक्षन्तं पूर्णयन्तं कर्णकृशत दिव्यसिंहं नमामि। गर्जन्तं गर्जयन्तं निजभुजपतलं शोतयन्तं हतन्तं रूपयन्तं तापयन्तं दिवि भुवि दिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं वरन्तं वीक्षन्तं पूर्णयन्तं कर्णिकृशत दिव्यसिंहं नमामि। गर्जन्तं गर्जयन्तं निजभुजपतलं शोतयन्तं हतन्तं रूपयन्तं तापयन्तं दिवि भुवि दिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं वरन्तं वीक्षन्तं पूर्णयन्तं कर्णिकृशत दिव्यसिंहं नमामि। इति श्री ब्रह्माण्ड पुराणे प्रह्लादोक्तं श्री नरसिंह कवचं सम्पूर्णम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादीश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोन्मुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं। जय नरसिंह श्री नरसिंह जय जय श्री नरसिंह। प्रह्लादेश जय पद्ममुख पद्मभृङ्गा। नमस्ते नरसिंहाय नमस्ते नरसिंहाय प्रह्लाददायिने हिरण्याकाशी पूर्वक्षः किलटङ्कानकालाये सीतो नरसिंह भरतो नरसिंह यतो यतो यामि ततो नरसिंह बहिर्नरसिंह हृदये नरसिंह नारसिंहमादीं शरणं प्रपद्ये। तवगार कमलवरे नका अद्भुत शृङ्गा ललिता हिरण्यकशिपु तानुभृङ्गा केशवदेता नरहरि रूपा जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे। तव कर कमल हरे नका अद्भुत शृङ्गा ललिता हिरण्यकशिपु अनुभृङ्गा केशवदेता नरहरि रूपा जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे। जय नरसिंहदेव जय नरहरि जय योग नरसिंह जय लक्ष्मी नरसिंह जय प्रहलाद महाराज जय प्रहलाद महाराज जय प्रभुपादा जय गुरुदेवा निताय गौर हरि बोल हरि बोल हरि बोल हरि बोल। श्री श्री भक्ति विनाश नरसिंहदेव भगवान की जय हो। भक्तराज प्रहलाद महाराज की जय हो। अनंत कोटि वैष्णवा वृंद की जय हो। निताय गौर प्रेमानंदे हरि हरि बोल।